प्रचोदयात् श्री अनगासहित दत्तात्रेय स्वामावाहयामि स्थापयामि पूजयामि आवाद सर्वे देवी देवतायै नमो नमः स्वामिवारे వచ్చి మీ ఎదురు కూర్చోడానికి భావించాలి దత్తాత్రేయ స్వామి అక్కడ సత్యనారాయణ స్వామి వారు స్థిరో భవ బలదో భవ సుముఖో భవ సుప్రసన్నో భవ జగద్రక్షో భవ స్థిరాసనం కురు ఆవాద సర్వే దేవీ దేవతాయ నమస్య స్థిరాసనం కురు హస్తయోః స్వామివారికి అర్ఘ్యపాద్యాలు ఇస్తున్నానికి భావించండి ఆతిథ్యం ఇస్తున్నాడుగా ఆవాద మండపదేవతాయ హస్తయో అర్ఘ్యం సమర్పయామి పాదయో పాద్యం సమర్పయామి ముఖే శుద్ధ ఆచమనీయాన్ సమర్పయామి తతస్య ప్రోక్షణాంచమహం కరిష్యే ప్రోక్షణాంచమహం కరిష్యే మహాదేవతాయై నమో నమః పంచామృతాలు చేశారు తపమ్యం విశ్వతో రత్వా అత్యతిష్టదశాంగుళం మురశయే వేదకం సర్వం యద్భూతం యశ్చ వద్యం ఉదామృతత్వశేషాణః యదన్నేనాదిరోహదే ఏతావానస్స మహిమా అతో ధ్యాయాగో సపూరుషః పాదోష విశ్వాభూతాని त्रिपादस्यामृतं दिवे त्रिपादोर्धवतयत्पूरुजा पादो श्रेयः भवात्मनः ततो विश्वन्यग्रामतो शासनार्षणे अभि तस्माद्विराडजायताद्विराजो अधिपूरुषः सजातो अत्यरिष्यता पश्चात्पुरोत्पुरः यत्पुरुषेण विशा देवा यज्ञवतन्मता वसन्तो अस्यासि राज्यं ग्रीष्मयुद्वस्रद्भिः सप्तास्यासन् हृदयः त्रिसप्तस्मितः कृताः देवा यद्यज्ञं तन्वानाः अवद्नं पुरुषं पशुं त्वं यज्ञं बर्हि च प्रोक्षन्नो वरसञ्जातमकृता तेन देवा अजयन्तसाद्या ऋषयश्च ये तस्मात् यज्ञात् सर्वहृदः मृतः सामानन्दरे चिन्ताकं तेजस्तस्माजायता तस्मादस्माजायन्ता एके च वयाततः गावो हजिन्नरे तस्माज्जात अजावयः यत्पुरुषं विदुः कल्पयन्नमुखं किमस्य को बाहुका भूरुगादापुश्चेते ब्राह्मणोऽस्य मुखमासीतो बाहुराजन्यः कृतः भूरुदरस्य द्वैस्यः पव्याकुं श्रोत्रो अजायत चन्द्रमामनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाम्या आसीदन्तरिक्षं शीर्ष्ण्योद्यौ समवर्तता पद्यामो मेधसस्तोत्रात् तदा लोकागं न कल्पयन्न वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णो दोषः सर्वान् रूपाणि विचक्रधीरः नामानि कृत्वा भवदन्यधास्ते दाता पुरस्तात् जमुदा जहारा शतविद्वान् सहस्रः तमेवं विद्वान् अमृतः भवति नान्यः पन्था विद्यते यनायावोऽहं यज्ञेन यज्ञमहेजं तदेवास्तानि धर्मान् प्रथमान्यासं तेह नाकं न हेमानसतन्ते यत्र पूर्वे सार्यासन्ति देवाः अब्जः सम्भूतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्ततादि तस्य त्वश्रा विदधद्रूपमेति तत्पुरुषस्य माजानमग्रे वेदाहमेतन्पुरुषं महान्तम् आदित्यवर्णो तस्य पुरस्तात् त्वमेवं विद्वान् अमृतः भवति नान्यः पन्था विद्यते अयनाय ओं प्रजापतश्च गर्भे अन्तः अजायमानो बहुधा व्यायते तस्य धीराः प्रजानन्ति नो मरीचीनां पदमश्चन्द वेदसः यो देवेभ्यो आदपदेयो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुजं ब्राह्मन् नयन्तः देवा अग्रे तदब्रुन्नु यस्वैवं ब्राह्मणो विद्या तस्य देवा सन्वसे ह्रीष्यते लक्ष्मी च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनिषाणा अमं मनिषाणा सर्वं मनिषाणा तस्यं जोरा वृणीमहे गातं यज्ञाय गातं यज्ञपदये दैवीं स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातवेशयं शं नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः